आञ्जनेयः कथं वा समुद्रम् अपारयत्? द्वितीयभागः। हनुमतः लङ्घनस्य अनुवर्तनात् पूर्वं द्वे पुरातने घटने स्मारणयोग्ये। पुरा कदाचित् इक्ष्वाकुवंशीयः राजा सगरः अश्वमेधयागदीक्षितः 60,000 पुत्रान् यागरक्षणाय प्रेषितवान्। परन्तु तान् सर्वान् अपि अतिक्रम्य अश्वः अदृश्यतां गतः। तम् अन्विषन्तः ते सगरपुत्राः भूमिं खनन्तः पातालपर्यन्तं गतवन्तः। अश्वे प्राप्ते कस्मादपि प्रमादात् भस्मीभूताः च। तेषां सगरपुत्राणां मोक्षाय तन्नप्ता भगीरथः गङ्गां पातालपर्यन्तम् अनयत्। तावता सागरः महान्तम् आकारम् आप्नोत्। अतः सागरः स्वम् इक्ष्वाकुवंशस्य अधमर्णः मनुते। पुनश्च पुरा कदाचित् पर्वताः पक्षयुक्ताः आसन्। स्वैरं नभसि उड्डयमानाः भूमिम् अवतरन्तः ते जन्तून् मनुष्यान् च त्रासयन्ति स्म। ऋषीणां क्लेशं पश्यन् क्रुद्धः इन्द्रः पर्वतानां पक्षान् वज्रायुधेन अखण्डयत्। मेनादेव्याः अपत्यं मैनाकः आत्मरक्षणाय सागरम् आश्रितवान्। वायुदेवस्य साहाय्येन त्वरया च सागरं प्राप्तः तस्मिन् निमग्नः च वज्रायुधात् रक्षितः अभवत्। एते द्वे पुरातने घटने अधुना रामकार्यसिद्ध्यर्थं हनुमतः पराक्रमस्य निरूपणार्थञ्च हेतु भवतः इति शीघ्रमेव प्रकटितं भवति। महेन्द्रपर्वतात् उत्पतितवतः आञ्जनेयस्य प्लवनवेगेन पुष्पिताः वृक्षाः उन्मूलिताः। ते पादपाः च सुन्दरदृश्यानि जनयन्तः दूरं तम् अनुगत्य अधः लवणार्णवे सौन्दर्यं प्रसारयन्तः न्यमज्जन्। वृक्षाणाम् आपृच्छनं सन्तीर्य आञ्जनेयः खगः सन् अडयत। तस्य छाया लवणार्णवे सुन्दरी विस्तीर्णा च अदृश्यत। तस्य रामदूतस्य वायुपुत्रस्य लङ्घनं वीक्ष्य सागरः साहाय्यं विधातुकामः अभवत्। स्वस्मिन् निमग्ने मैनाके कृतज्ञताम् उद्बोधयन् वायुपुत्रं प्रति आतिथ्यनिवेदनम् उपादिशत्। यथा पिता हिमवान् तोयनिधि अवगाह्य पृथिव्याः मानदण्डः इव तिष्ठति, तथा मैनाकः सागरम् अवगाह्य बृहदाकारं प्राप्य हनुमतः मार्गमध्ये उदतिष्ठत्। उत्थितं पर्वतं विघ्नं मन्यमानः मनोजवः तं हस्तेन प्रहृत्य अग्रे गन्तुं प्रायतत। तत्पराक्रमेण सन्तुष्टः मैनाकः मनुष्यरूपी सन् स्वस्य शिखरेषु प्रत्यक्षः अभवत्। स्वं परिचाययन् मैनाकः पूर्वतन्यौ घटने वर्णयित्वा वायुदेवाय स्वस्य कृतज्ञतां प्राकटयत्। अपि च इक्ष्वाकुवंशाय सागरस्य कार्तज्ञ्यं न्यवेदयत्। प्रत्युपकाररूपेण विश्रान्त्यवसरं कल्पयन् छायां फलानि जलञ्च धरन् स्वं वर्धितवान् इत्यपि असूचयत्। जितेन्द्रियः आञ्जनेयः रामकार्ये एकाग्रतां वहन् मैनाकसागरयोः आतिथ्यम् अपि पुरस्कुर्वन् हस्तस्पर्शेन पर्वतं सन्तोष्य
लङ्कां प्रति डयनम् अन्ववर्तत। वयं तु किञ्चित् कालं तस्मिन् पर्वते विश्रान्तिं स्वीकुर्वन्तः इव अतीतम् अध्वानम् अवलोकमानाः रोमाञ्चकारिणीः पूर्वघटनाः स्मरन्तः भविष्यतः प्रतीक्षां कुर्मः। अस्माकं क्षमायाः फलरूपेण आञ्जनेयस्य गमनानन्तरं घटितम् इन्द्रमैनाकवृत्तान्तम् अपि ज्ञास्यामः। सीतान्वेषणे व्यापृताय हनूमते दर्शितं प्रत्युपकारं दृष्ट्वा प्रीतः इन्द्रः मैनाकं पक्षकर्तनभीतेः अमोचयत्। अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम्। रामायणं सुन्दरकाण्डं प्रथम अध्यायः 39+100तमः श्लोकः। मैनाकाय दत्तं वरं वयं स्वार्थम् अपि दत्तं मन्यमानाः धर्माचरणे नितरां कृतमतयः भवेम।